भवत्प्रभावा विदुरा हि गोपाः तरुप्रपादादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनो वितेनुः तत्रोपनन्दाभिदगोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं बृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्याः विधाय गोष्ठीनमतक्षणेन त्वदन्विदत्वज्जननी निविष्टगरिष्ठयानानुगता विचेलुः अणोमणोज्ञध्वनिधेनुपाली गुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैर्घ्यम् निरीक्ष्य वृन्दावनमीशनन्दप्रसूनकुन्दप्रमुगद्रुमौघम् अमोददाशात्फलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेषु अशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली विमिश्रितपर्यगलोकदास्त्वम् अरालमार्गागतनिर्मलापां मरालकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशतलोभनीयं मयूकमालाशबलं मणीनां विरिञ्च लोकस्पृशमुच्चशृङ्गैः गिरिं च गोवर्धनमैक्षतास्त्वं समं ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवदीमिवैकां तथा विदेस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोदकुमारकैस्त्वं समीरगेहाधिप पाहि रोगात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।